श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रम् देव्युवाच देवदेवमहादेव त्रिकालज्ञमहेश्वर करुणाकरदेवेश भक्तानुग्रहकारका अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः ईश्वर उवाच देवी साधुमहाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनम् सर्वदारिद्रशमनम् श्रवणाद्भुक्तिमुक्तिदम् राजवश्यकरं दिव्यं गुह्याद्गुह्यतरं परम् दुर्लभम् सर्वदेवानाम् चतुष्षष्टिकलास्पदम् पद्मादीनम् वरान्तानाम् विधीनां नित्यदायकम् समस्तदेव संसेव्यमणिमाब्द्यष्टसिद्धिदम् किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्याद्यवक्ष्यामि समाहितमनः शृणुः अष्टोत्तरशतास्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करन्यास स ध्यानम् वन्दे पद्माकरम् प्रसन्नवदनाम् सौभाग्यदाम् भाग्यदाम् हस्ताभ्यामभयप्रदाम् भ्या मणिगणैर्नानाविधैर्भूषिताम् भक्ताभीष्टफलप्रदाम् हरिहरब्रह्मादिभिः सेविताम् पार्श्वैपङ्कजशङ्कपद्मनिभिर्वुक्ताम् सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यम् ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदाम् श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम् वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टाम् विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीम् नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिमनगां हरिवल्लभाम् अशोकममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीम् पद्मसुन्दरीम् पद्मोद्भवा पद्ममुखीम् पद्मनाभप्रियां रमाम् पद्ममालाधरां देवीं पद्मिनीं पद्मगन्दिनीम् पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीम् प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरी चतुर्भुजाम् चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं शिवा सतीम् विमलां विश्वजननीं तुष्टिं दारिद्रनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियां भास्करीं बिल्वनिलयं वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गं हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां नृपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयाम् नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षिं नारायणसमाश्रितां दारिद्रध्वंसिनीं देवीं सर्वोपद्रववारिणीम् नवदुर्गाम् महाकाळीम् ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नाम् नमामि भुवनेश्वरीम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजाम् वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मीः प्रसीद सततं नमतां शरण्ये त्रिकालं ये जपे द्विद्वान् षण्मासं विजितेन्द्रियः दारिद्रध्वंसनम् कृत्वा सर्वमावोप्नोत्य यत्नतः देवी सहस्रेषु पुण्यमष्टोत्तरम् शतम् येन श्रियमवाप्नोति कोटिजन्म भृगुवारे शतं धीमान् पठेद्वत्सर मात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनम् नाम स्तोत्रमम् वा परम् शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भुक्त्वा तु विपुलान् अस्या सायुज्यमाप्नुयात् प्रातःकाले पठेन् नित्यम् सर्वदुःखोपशान्तये पठन्स्तु चिन्तयेद्देवीम् सर्वाभरणभूषितम्